कमला कुचो चुककुं कुमतो नियता रुणिता तुलनीलतनु कमला कुचु चुककुं कमलायतलोचनलोकपते विजयी भववेङ्कटशैलपते शतर्मुखषण्मुखपञ्चमुखप्रमुखा किल दैवतमौलिमने चरनागतवत्सलसारनिधे परिपालय मां वृषशैलपते अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपरा दशतैः त्वरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे अतिवेङ्कटशैलमुदारमतेर्जनताधिमताधिकदानरतात् परदेवतया घदिता निगमयिकमला दयितान्नपराङ्कलये कलवेनुरवा वसगोपवदो शतकोटिवृतात् मरकोटिसमात् प्रतिपल्लभिकाभिमतात् सुखदात् वसुदे वसुतान्नपराङ्कलये अभिरामगुना करदा शरदे जगदे कदनुर्धरदि रमते विभो वरदो भवदेवदया जलदे अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजाञ्च सुकायमोघशरम् अपहय रघुध्वयमन्यमहां न कथाञ्चन काञ्चन जातु भजे विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेशप्रसीद प्रसीद प्रियं प्रयच्छ प्रयच्छ अहं दूरदस्ते पदाम्भोज युग्मा प्रणामुच्चाया सेवां करोमि सकृत्सेवया नित्या सेवा फलां त्वां प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषा न शेषान्हितान् हरे क्षमस्त्वं क्षमस्त्वं शेषशैलशिकामने अज्ञानिना मया दोषा न शेषान् हितान् हरे क्षमस्त्वं क्षमस्त्वं शेषशैलशिकामने